नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरला बैंक इति नाम्नः विख्याते केरल सर्वकार वित्तालये अभिलेखक मुद्रास्वामी तस्तिकासु PSC संघः अपेक्षां स्वीकरोति। सामान्य विभागे 7,200, सहकारी संघे 2,000 कर्मकरेभ्यः अपि अवसराः लभन्ते। केरल वित्तालयस्य चरित्रे इदं प्रथमतया एव PSC संघः नियमनं करोति। 19,200 वर्षे प्राबल्ये आगतस्य केरल वित्तालये 5,000 परं कर्मकराः सन्ति। 50,000 कोटि रूप्यकाणां ऋणवितरणं कृत्वा राज्यस्य पञ्चमवित्तालयः इति ख्यातिं च अलभत। सहकारी मेखलायाम् एशियाराष्ट्रेषु प्रथमस्थानम्, आगोलतले 8मस्थानं च अलङ्करोति केरळराज्यवित्तालयः। धन्यवादः।